नमस्ते अहमद्य पञ्चतन्त्रस्य लब्धप्रणाशतन्त्रे विद्यमानां नन्दवररुचिकथां कथयामि कथायाः परिचयश्लोकः एवमस्ति न किं दद्यान्न किं कुर्यात् स्त्रीभिरभ्यर्थितो नरः अनश्वा यत्र हेषन्ते तत्र पर्वणि मुण्डितम् प्रख्यातबलपौरुषः ರಾಜಸಸಮೂಹೈ ನಮಸ್ಕೃತ ಶರಚ್ಛಾಂಕಿರಣಲಯ ಸುಧ್ರಪ್ಯ ಪೃಥಿವ್ಯಾ ಭರ್ ನಂದೋ ನಾಮ ಅಸ್ತಿ ತರ್ವಶಾಸ್ತ್ರಕೋವಿದ ನಾಮ ಸಚಿವ ಅಸ್ತಿ ವರರುಚೇ ಜಾಯ ಪ್ರಣಯಕಲಹ ಕು ಸಾಚ ವಲ್ಲಭೇನ ಅನೇಕ ಪ್ರಕಾರ ಪರಿತೋಷ್ಯಮ ಅ ಪ್ರಸೀದತಿ ತರರುಚಿ ಅಬ್ರವೀತ್ ಭ್ರೆ ಯಾ ಪ್ರಕಾರೇಣ್ಯಸಿ ತಂ ವದ ನಿಶ್ಚಿತ್ಯ ಕರೋ ತೀ ಶಿರ ಮುಂಡಯಿತ್ ಮದ್ಯೋ ನಿಪತಸಿ ತಿಮುಖಿ ಭಿ ತುಷಿತೆ ಚ ಪ್ರಸನ್ನ ಅಭವತ್ अथ नन्दस्य भार्यापि तथैव कुपिता प्रसाद्यमाना अपि न तुष्यति नन्दः उक्तवान् भद्रे त्वया विना मुहूर्तमपि न जीवामि पादयोः पतित्वा त्वां प्रसादयामि ब्रवीत् यदि खलीनं मुखे प्रक्षिप्य अहं तव पृष्ठे समारूह्य त्वां धावयामि धावितहत्वम् यदि अश्ववत् ह्रेष्यसे तदा प्रसन्ना भवामि राज्ञापि तथैव अनुष्ठितम् अथ प्रभात समये राज्ञः समीपे वररुचिरागतः तं च दृष्ट्वा राजा पृष्टवान् भो वररुचे कस्मिन् पर्वणि मुण्डितं शिरस्त्वया सोऽब्रवीत् तो न किं दद्यान्न किं कुर्यात् स्त्रीभिरभ्यर्थितो नरः अनश्वा यत्र हेषन्ते तत्र पर्वणि मुण्डितम् धन्यवादः